सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। खानिलाग्न्यब्धरित्र्यन्तं स्रक्फणीवोद्गतं यतः ध्वान्तच्छिदे नमस्तस्मै हरये बुद्धिसाक्षिणे। अलब्ध्वातिशयं यस्माद्व्यावृत्तास्तमबाधयः गरीयसे नमस्तस्मा अविद्याग्रन्थिभेदिने। द्वितीयस्य अध्यायस्य आदिमयोः श्लोकयोः पूर्वपक्षः उपस्थापितः। वेदान्तवाक्यम् एव आत्मज्ञानसाधनम् इति व्याप्तिर्नास्ति। कुतः? कदाचित् अन्येभ्योऽपि साधनेभ्यः ज्ञानं जायमानं दृश्यते। तदेव अनयोः श्लोकयोरुक्तं भवति। अनयोः ज्ञानस्य चत्वारि साधनानि प्रदर्शितानि सन्ति। प्रथमतः कृत्स्नानात्मनिवृत्तिः। समाधिदशायां कृत्स्नस्यापि अनात्मनो निवृत्तिर्भवति। तदा केवलम् आत्मा एव शिष्यते इति तत्र केवलस्य आत्मनः अद्वितीयस्य आत्मनः निष्प्रपञ्चस्य आत्मनः अनुभवः तदा भवति। तत्र वाक्यश्रवणं विनैव ज्ञानमुदेति इति एकं साधनं। द्वितीयं श्रुतवाक्यस्मृतेः। श्रुतं कदाचित् स्मृतं वाक्यं अन्यदा कदाचित् स्मृत्वा ज्ञानं प्राप्नोति कश्चन। तत्र भृगुः दृष्टान्तत्वेन उपस्थापितः। तृतीयं स्मार्यते च वचोपरः इति। अन्यः कश्चन आचार्येण वचः स्मार्यते यथा श्वेतकेतुः। भूयः श्रवणेन वाक्यार्थं स्मारितः सन् सः ज्ञानम् अवाप्नोत् इति तृतीयं साधनं। चतुर्थं साधनं किं? वाक्यश्रवणमेव। सकृत् वाक्यं श्रुत्वैव कश्चन ज्ञानं प्राप्नोति। एतदपि कदाचित् दृश्यते। यः उत्तमः अधिकारी भवति सः वाक्यश्रवणादेव ज्ञानं प्राप्नोति। तस्य स्मरणं वा स्मारणं वा
समाध्यनुष्ठानं मा नापेक्षितं भवति। एवं सति तत्र वाक्यमेव ज्ञानजनकम् इति नियमो नास्ति। तस्मात् सिद्धान्तिना यदुक्तमासीत्, सिद्धान्तिना यदभ्युपगम्यते वेदान्तवाक्यमेव ज्ञानसाधनमिति तन्न साधु इति पूर्वपक्षः। द्वाभ्यां श्लोकाभ्यां न, वस्तुतः त्रिभिः श्लोकैः त्रिषु श्लोकेषु त्रिषु श्लोकेषु प्रथमः श्लोकः प्रतिज्ञा वर्तते, ग्रन्थारम्भ प्रतिज्ञा वर्तते, प्रकरणारम्भ प्रतिज्ञा। तत्र प्रकरणे किमुच्यते इत्येतत् प्रथमे श्लोके अभिहितम्। द्वितीयेन तृतीयेन च श्लोकेन पूर्वपक्षः उपस्थापितः। इदानीं चतुर्थश्लोकादारभ्य सिद्धान्तः तत्र पठामः। सिद्धान्ती ब्रूते मूले नायमनैकान्तिको हेतुः यतः सर्वोऽयं महिमा ज्ञेयो। श्लोकः सर्वोऽयं महिमा ज्ञेयो वाक्यस्यैव यथोदितः वाक्यार्थन्न ह्यते वाक्यात् कश्चिज्जानाति तत्त्वतः। पूर्वपक्षिणः मते अयं हेतुः अनैकान्तिकः। अनैकान्तिकः इत्युक्ते व्यभिचारी वर्तते। कः हेतुः? वाक्यरूपः हेतुः। वेदान्तवाक्यरूपः हेतुः व्यभिचारी वर्तते, अनैकान्तिको वर्तते। इत्युक्ते वाक्यात् अन्येनापि हेतुना कदाचित् ज्ञानमुत्पद्यमानं दृश्यते इति कृत्वा यत्र यत्र ज्ञानं तत्र तत्र वाक्यश्रवणम् इति व्याप्तिर्नास्ति। तस्याः व्याप्तेः कदाचित् भङ्गो भवति। कुतः? अन्यान्यपि त्रीणि साधनानि वर्तन्ते इत्यतः अयं हेतुः अनैकान्तिकः इति पूर्वपक्षिणः अभिप्रायः। तत्र सिद्धान्ती ब्रूते नायमनैकान्तिको हेतुरिति। अयं हेतुः इत्युक्ते वेदान्तवाक्यरूपः हेतुः अनैकान्तिको न भवति। कुतः? यतः सर्वोऽयं महिमा ज्ञेयो वाक्यस्यैव यथोदितः। सर्वः अयं यथोदितः महिमा वाक्यस्य एव ज्ञेयः। सर्वः अयं यथोदितः, यथोक्तः। यथोक्तः इत्युक्ते वाक्यश्रवणेन, वाक्यस्मरणेन, वाक्यस्मारणरूपेण च ज्ञानोत्पादनलक्षणः महिमा। महिमा ईदृशः महिमा वर्तते।
ಶ್ರವಣಸ್ಮರಣಸ್ಮಾರಣರೂಪೇಣ ಜ್ಞಾನೋತ್ಪಾದನಲಕ್ಷಣಃ ಮಹಿಮಾ ಕಸ್ಯಚಿದ್ವಾಕ್ಯಶ್ರವಣಾತ್ ಜ್ಞಾನೋತ್ಪತ್ತಿರ್ಭವತಿ ಕಸ್ಯಚಿದ್ವಾಕ್ಯಸ್ಮರಣೇನ ಜ್ಞಾನೋತ್ಪತ್ತಿರ್ಭವತಿ ಕಸ್ಯಚಿದ್ವಾಕ್ಯಸ್ಮಾರಣೇನ ಜ್ಞಾನೋತ್ಪತ್ತಿರ್ಭವತಿ. ಏವಂ ಏತಾನಿ ತ್ರೀಣ್ಯಪಿ ಸಾಧನಾನಿ ವಸ್ತುತಃ ವಾಕ್ಯಸ್ಯ ಏವ ಮಹಿಮಾ ಭವತಿ. ಇತ್ಯುಕ್ತೆ ವಸ್ತುತಃ ಏಷು ತ್ರಿಷು ಅಪಿ ಸಾಧನೇಷು ಏಷು ತ್ರಿಷ್ವಪಿ ಜ್ಞಾನೋತ್ಪತ್ತಿದ್ವಾರೇಷು ವಸ್ತುತಃ ವಾಕ್ಯಮೇವ ಸಾಧನಂ ಭವತಿ. ವಾಕ್ಯಶ್ರವಣಂ ಚೇತ್ ತತ್ರಾಪಿ ವಾಕ್ಯಂ ವರ್ತತೆ. ವಾಕ್ಯಶ್ರವಣೇನ ಜ್ಞಾನೋತ್ಪದ್ಯತೆ ಇತ್ಯುಕ್ತೆ ವಾಕ್ಯಂ ವಿನಾ ಜ್ಞಾನಂ ನೋತ್ಪದ್ಯತೆ ಖಲು. ತತ್ರಾಪಿ ವಾಕ್ಯಾದೇವ ಜ್ಞಾನಮುತ್ಪದ್ಯತೆ ವಾಕ್ಯೇನೈವ ಜ್ಞಾನಮುತ್ಪದ್ಯತೆ ಇತಿ ಕೃತ್ವಾ ವಾಕ್ಯಮೇವ ತತ್ರ ಪ್ರಮಾಣಂ ಭವತಿ. ಯದಿ ವಾಕ್ಯಸ್ಮರಣೇನ ಜ್ಞಾನೋತ್ಪತ್ತಿಃ ತತ್ರಾಪಿ ವಾಕ್ಯಮೇವ ಸಾಧನಂ. ಅಪಿ ಚ ಯತ್ರ ವಾಕ್ಯಸ್ಮಾರಣೇನ ತತ್ರಾಪಿ ವಾಕ್ಯೇನೈವ ಜ್ಞಾನಂ ಭವತಿ ಇತಿ ಕೃತ್ವಾ ವಾಕ್ಯಮೇವ ಜ್ಞಾನಂ ಭವತಿ. ಏಷು ತ್ರಿಷ್ವಪಿ ಸ್ಥಳೇಷು ವಾಕ್ಯಂ ವಿನಾ ಜ್ಞಾನೋತ್ಪತ್ತಿರ್ನ ಭವತಿ. ತಸ್ಮಾತ್ ವಾಕ್ಯರೂಪಃ ಹೇತುಃ ಏಷು ತ್ರಿಷ್ವಪಿ ನ ವ್ಯಭಿಚರತಿ ಇತ್ಯಭಿಪ್ರಾಯಃ. ಚತ್ವಾರಿ ಸಾಧನಾನ್ಯುಕ್ತಾನಿ ಏಷು ಚತುರ್ಷು ಸಾಧನೇಷು ತ್ರಿಷು ಸಾಧನೇಷು ವಾಕ್ಯಸ್ಯ ವ್ಯಭಿಚಾರೋ ನಾಸ್ತಿ. ತರ್ಹಿ ಕಿಂ ಅವಶಿಷ್ಯತೆ ಇತಿ ಚೇತ್ ಏಕಮವಶಿಷ್ಯತೆ. ಪ್ರಥಮಂ ಸಾಧನಂ ಕಿಂ ಕೃತ್ಸ್ನಾನಾತ್ಮನಿವೃತ್ತೌ ಇತಿ. ಸಮಾಧಿದಶಾಯಾಂ ಕಶ್ಚನ ವಾಕ್ಯಂ ನ ಶೃಣೋತಿ ಕಿಂತು ಅಷ್ಟಾಂಗಯೋಗಮನುಷ್ಠಾಯ ಸಮಾಧಿಂ ಲಭತೆ. ಸಮಾಧೌ ಸಹ ವಾಕ್ಯಂ ವಿನೈವ ಜ್ಞಾನಂ ಪ್ರಾಪ್ನೋತೀತಿ ಪೂರ್ವಪಕ್ಷಿಣೋಕ್ತಮಾಸೀತ್. ತತ್ರ ಸಿದ್ಧಾಂತಿ ಬ್ರೂತೆ ತಥಾ ನ ಭವತಿ. ಸಮಾಧೌ ಜ್ಞಾನಂ ವಸ್ತುತಃ ನ ಭವತ್ಯೇವ. ತತ್ರ ಅನಾತ್ಮನಿವೃತ್ತಿರ್ಭವತಿ. ಕಂಚಿತ್ ಕಾಲಂ ಅನಾತ್ಮ ನ ದೃಶ್ಯತೆ ಕಿಂತು ತತ್ರಾಪಿ ಅಜ್ಞಾನಂ ವರ್ತತೆ ಏವ ಇತಿ ಕೃತ್ವಾ ಪ್ರಥಮಂ ಯತ್ ಸಾಧನಂ ಪೂರ್ವಪಕ್ಷಿಣಾ ಉಪದರ್ಶಿತಂ ತದ್ವಸ್ತುತಃ ಸಾಧನಮೇವ ನ ಭವತಿ. ತ್ರೀಣ್ಯೇವ ವಸ್ತುತಃ ಸಾಧನಾನಿ ಪೂರ್ವಪಕ್ಷಿಣಾ ಪ್ರದರ್ಶಿತಾನಿ. ತೇಷು ತ್ರಿಷ್ವಪಿ ವಸ್ತುತಃ ವಾಕ್ಯಂ ಅವ್ಯಭಿಚಾರಿ ವರ್ತತೆ. ತಸ್ಮಾದ್ ವಾಕ್ಯಸ್ಯೈವ ಮಹಿಮಾ ಜ್ಞೇಯಃ. ದ್ವಿತೀಯಾರ್ಧಃ ಕುತಃ ವಾಕ್ಯಸ್ಯೈವ ಮಹಿಮಾ ಜ್ಞೇಯಃ ಇತ್ಯುಚ್ಯತೆ ಇತಿ ಚೇತ್ ಹಿ ಇತ್ಯುಕ್ತೆ ಯಸ್ಮಾತ್ ಕಶ್ಚಿದ್ ವಾಕ್ಯಾದೃತೆ ವಾಕ್ಯಾರ್ಥಂ ತತ್ವತಃ ನ ಜಾನಾತಿ. ಕಶ್ಚಿದಪಿ ಮುಮುಕ್ಷುಃ ವಾಕ್ಯಾದೃತೆ ವಾಕ್ಯಂ ವಿನಾ. ಅತ್ರ ಋತೆ ಯೋಗೆ ಪಂಚಮಿ. ವಾಕ್ಯಾದೃತೆ ಇತ್ಯುಕ್ತೆ ವಾಕ್ಯಂ ವಿನಾ ವಾಕ್ಯಾರ್ಥಂ ತತ್ವತಃ ನ ಜಾನಾತಿ. ಕಶ್ಚಿದಪಿ ವಾಕ್ಯಾರ್ಥಂ ಜ್ಞಾತುಂ ಸಮರ್ಥೋ ನ ಭವತಿ ವಾಕ್ಯಶ್ರವಣಂ ವಿನಾ ವಾಕ್ಯಂ ವಿನಾ.
तस्मात् वाक्यरूपः हेतुः क्वचिदपि न व्यभिचरति। तत्र व्याख्यानम् इदानीं सिद्धान्तयति नायमिति मूले नायमनैकान्तिको हेतुः यतः इति। लिङ्गस्मरणस्य गमकत्वेपि यथा न लिङ्गस्यागमकत्वम् एवं वाक्यस्मरणस्य गमकत्वेपि न वाक्यागमकत्वम्। स्मरणस्य उभयत्रापि द्वारत्वादित्याह सर्वोऽयमिति। यथा अनुमितौ लिङ्गस्मरणं क्रियते खलु, कदाचित् यदा लिङ्गं दृश्यते तदैव अनुमितिर्भवति। पर्वतो वह्निमान् धूमादिति यदा धूमं पश्यति तदैव कश्चन पुमान् अनुमीयात्। कश्चन पुमान् अनुमिमीते। किन्तु कदाचित् धूमं पश्यति, धूमदर्शनकाले एव तस्य अनुमितिर्न भवति। किन्तु अन्यदा कदाचित् कञ्चित् कालानन्तरम् अन्यत्र क्वचित् स्थित्वा धूमम् अपश्यन्नेव तत्र धूमं स्मरन् वह्निम् अनुमिमीते। अत्र किं भवति? लिङ्गस्मरणम् अनुमितिसाधनं भवति। यदा लिङ्गं पश्यन् एव अनुमिमीते तदा लिङ्गदर्शनम् अनुमितिसाधनम् इति वक्तुं शक्यते। किन्तु यदा लिङ्गं स्मरन् अनुमिमीते तदा लिङ्गस्मरणम् अनुमितिसाधनम् इति वक्तुं शक्यते। एवं सति अनुमानस्य साधनद्वयम् अवगन्तव्यं भवेत्। एकं लिङ्गदर्शनम् अपरं लिङ्गस्मरणम् इति। किन्तु तथा नाभ्युपगम्यते खलु। लिङ्गदर्शनम् अनुमितेः साधनं, लिङ्गस्मरणम् अनुमितेः साधनम् इति पृथक्तया साधनत्वं नावगम्यते वस्तुतः। यद्यपि लिङ्गस्मरणं साधनं भवति तथापि तत्र वस्तुतः गमकं लिङ्गमेव भवति। लिङ्गदर्शने अपि लिङ्गमेव साधनं भवति, लिङ्गस्मरणे अपि लिङ्गमेव लिङ्गस्मरणद्वारा यदा अनुमितिर्भवति तदापि लिङ्गमेव साधनं भवति इत्येवोच्यते। तथैव अत्रापि यदि वाक्यश्रवणेन ज्ञानं जायते वा यदि वा वाक्यस्मरणेन वा स्मारणेन वा ज्ञानं जायते तत्रापि वस्तुतः वाक्यादेव ज्ञानं जायते इत्यवगन्तव्यम्। तदेवोच्यते लिङ्गस्मरणस्य गमकत्वे अपि। यद्यपि कदाचित् लिङ्गस्मरणं गमकं भवति, गमकम् इत्युक्ते ज्ञापकं भवति, साध्यस्य ज्ञापकं भवति। लिङ्गम् इत्युक्ते साध्यानुमानस्य साधनं भवति। यथा पर्वते वह्नेः गमकं भवति लिङ्गस्मरणं, धूमरूपलिङ्गस्मरणं। तथापि लिङ्गस्य अगमकत्वं, लिङ्गस्मरणस्य गमकत्वेपि लिङ्गस्य गमकत्वं वर्तते। तस्य अगमकत्वं नास्ति। लिङ्गं तत्र गमकमेव सत्तिष्ठति। एवं
ವಾಕ್ಯಸ್ಮರಣಸ್ಯ ಗಮಕತ್ವೇ ಅಪಿ ವಾಕ್ಯಾಗಮಕತ್ವಂ ತಥೈವ ಅತ್ರ ಪೂರ್ವಪಕ್ಷಿಣ ಉಪದರ್ಶಿತೆ ಸಾಧನೆ ಅಪಿ ವಾಕ್ಯಸ್ಮರಣಸ್ಯ ಗಮಕತ್ವೇ ಅಪಿ ಯದ್ಯಪಿ ತತ್ರ ವಾಕ್ಯಸ್ಮರಣಂ ಗಮಕಂ ಭವತಿ ಕದಾಚಿತ್ ತಥಾಪಿ ತತ್ರ ವಾಕ್ಯಸ್ಯ ಅಗಮಕತ್ವಂ ನಾಸ್ತಿ ಇತ್ಯುಕ್ತೆ ವಾಕ್ಯಂ ಗಮಕಂ ಭವತ್ಯೇವ ವಾಕ್ಯಂ ಜ್ಞಾನಜನಕಂ ಭವತ್ಯೇವ ತತ್ರ ವ್ಯಭಿಚಾರೋ ನಾಸ್ತಿ ಯಥಾ ಅಹಂ ಉಪಲೋಚನೇನ ಪಶ್ಯಾಮಿ ಇತ್ಯುಕ್ತೆ ಅಹಂ ಲೋಚನೇನ ನ ಪಶ್ಯಾಮಿ ಇತಿ ವಕ್ತುಂ ನ ಶಕ್ಯತೆ ಖಲು. ಲೋಚನಂ ತು ವಾಸ್ತವಂ ದರ್ಶನ ಸಾಧನಂ ಭವತಿ ಚಕ್ಷುಃ ತತ್ರ ಉಪಲೋಚನಂ ತತ್ತು ತತ್ರ ಸಹಾಯಕ ಮಾತ್ರಂ ಭವತಿ. ತಥೈವ ಅತ್ರ ವಾಕ್ಯಶ್ರವಣಂ ವಾ ವಾಕ್ಯಸ್ಮರಣಂ ವಾ ತತ್ರ ಅಂಗರೂಪಂ ಭವತಿ ನ ತು ಮುಖ್ಯಂ ಸಾಧನಂ. ಮುಖ್ಯಂ ಸಾಧನಂ ತು ತತ್ರ ವಾಕ್ಯಮೇವ. ವಾಕ್ಯಂ ತು ಸರ್ವತ್ರ ಅವ್ಯಭಿಚಾರಿ ತಿಷ್ಠತಿ. ಅವ್ಯಭಿಚಾರಿ ಸಾಧನತ್ವೇನ ಸರ್ವತ್ರ ವಾಕ್ಯಂ ವರ್ತತೆ. ಸ್ಮರಣಸ್ಯ ಉಭಯತ್ರಾಪಿ ದ್ವಾರತ್ವಾದಿತ್ಯಾಹ. ಉಭಯತ್ರಾಪಿ ಇತ್ಯುಕ್ತೆ ದೃಷ್ಟಾಂತೆ ದಾರ್ಷ್ಟಾಂತೆ ಚ ಸ್ಮರಣಸ್ಯ ದ್ವಾರತ್ವಂ ವರ್ತತೆ. ಸ್ಮರಣಂ ಕೇವಲಂ ದ್ವಾರಂ ಭವತಿ. ವಸ್ತುತಃ ಸಾಧನಂ ತು ವಾಕ್ಯಮೇವ. ವಸ್ತುತಃ ಜನಕಂ ವಾಕ್ಯಮೇವ ಭವತಿ. ಸ್ಮರಣಂ ಕೇವಲಂ ದ್ವಾರಂ ಭವತಿ ತತ್ರ ಇತ್ಯುಕ್ತೆ ದಾರ್ಷ್ಟಾಂತೆ ವಾಕ್ಯಮೇವ ಜನಕಂ ಭವತಿ, ದೃಷ್ಟಾಂತೆ ಲಿಂಗಂ ಜನಕಂ ಭವತಿ ಇತ್ಯಭಿಪ್ರಾಯಃ. ಯತ್ ಪುನರುಕ್ತಂ ಕೃತ್ಸ್ನಾನಾತ್ಮನಿವೃತ್ತೌ ಇತಿ ತತ್ರಾಪಿ ಪ್ರಪಂಚಾಭಾವವ್ಯತಿರಿಕ್ತ ನಿರತಿಶಯಾನಂದರೂಪ ಬ್ರಹ್ಮಾಧಿಗತಿ ನ ವಾಕ್ಯಂ ವಿನಾ ಸಂಭವತಿ. ತಸ್ಯ ವೇದಾಂತವಾಕ್ಯವ್ಯತಿರಿಕ್ತ ಪ್ರಮಾಣಗೋಚರತ್ವಾದಿತ್ಯಾಹ ವಾಕ್ಯಾರ್ಥಮಿತಿ. ಅಯಂ ದ್ವಿತೀಯಸ್ಯ ಪೂರ್ವಾರ್ಧಸ್ಯ ಸಂಬಂಧಃ ಅಯಂ. ಯತ್ ಪುನರುಕ್ತಂ ವಸ್ತುತಃ ತ್ರಿಷು ಸಾಧನೇಷು ತ್ರಿಷು ಸ್ಥಾನೇಷು ವಾಕ್ಯಮೇವ ಅವ್ಯಭಿಚಾರಿ ತಿಷ್ಠತಿ. ಕಿಂತು ತತ್ರ ಪ್ರಥಮಂ ಯತ್ ಸಾಧನಮಭಿಹಿತಮಾಸೀತ್ ಕೃತ್ಸ್ನಾನಾತ್ಮನಿವೃತ್ತಾವಿತಿ ತತ್ರ ವಾಕ್ಯಂ ನಾಸ್ತಿ ಇತಿ ಕಶ್ಚನ ಚೋದ್ಯೇತ. ತದಾ ಕಶ್ಚನ ಚೋದಯೇತ್. ತದಾ ತಸ್ಯೋತ್ತರಮೇವ ಮುಚ್ಯತೆ. ಕೃತ್ಸ್ನಾನಾತ್ಮನಿವೃತ್ತೌ ಇತಿ ಯದುಕ್ತಂ ತತ್ರಾಪಿ ಪ್ರಪಂಚಾಭಾವವ್ಯತಿರಿಕ್ತ ನಿರತಿಶಯಾನಂದರೂಪ ಬ್ರಹ್ಮಾಧಿಗತಿ. ತತ್ರಾಪಿ ಬ್ರಹ್ಮಾಧಿಗತಿ ಕೇವಲೇನ ಸಮಾಧ್ಯನುಷ್ಠಾನೇನ ನ ಭವತಿ. ಕೇವಲಂ ಚಿತ್ತವೃತ್ತಿ ನಿರೋಧದ್ವಾರ ತಾತ್ಕಾಲಿಕೇನ ದ್ವೈತನಿವರ್ತನೇನ ಬ್ರಹ್ಮಾವಗತಿರ್ನ ಭವತಿ. ತತ್ರಾಪಿ ಅಜ್ಞಾನಮೇವ ತಿಷ್ಠತಿ. ಸಹ ಯದಾ ಸಮಾಧೇಃ ವ್ಯುತ್ಥಿತೋ ಭವತಿ ತದಾ ಭೂಯೋಪಿ ಅಜ್ಞಾನಿ ಏವ ತಿಷ್ಠತಿ. ವ್ಯುತ್ಥಾನದಶಾಯಾಂ ಸಹ ಜ್ಞಾನಿ ನ ದೃಶ್ಯತೆ. ಸಹ ಬ್ರೂತೆ ಮಯಾ ಕಂಚಿತ್ ಕಾಲಂ ಸಮಾಧಿಃ ಅನುಭೂತಃ
ತಸ್ಮಿನ್ ಸಮಾಧೌ ಮಯಾ ನಿರತಿಶಯಂ ಸುಖಂ ಅನುಭೂತಂ ಇದಾನೀಂ ತತ್ಸುಖಂ ನಾಸ್ತಿ ಮಯಾ ಭೂಯೋಪಿ ಸಮಾಧಿಂ ಪ್ರಾಪ್ಯ ತತ್ಸುಖಂ ಪ್ರಾಪ್ತವ್ಯಂ ಇತಿ ಸಹ ಬ್ರೂತೆ. ಏವಂ ಕಃ ಬ್ರೂಯಾದಿತಿ ಚೇತ್ ಅಜ್ಞಾನಿ ಏವ ಬ್ರೂಯಾತ್ ನ ತು ಜ್ಞಾನಿ. ವಿದ್ವಾನ್ ಕದಾಚಿದೇವಂ ನ ಬ್ರೂಯಾತ್ ಮಯಾ ಕಸ್ಯಾಂಚಿದ್ ಅವಸ್ಥಾಯಾಂ ಕಸ್ಯಾಂಚಿತ್ ಸ್ಥಿತೌ ಮಯಾ ಸುಖಂ ಪ್ರಾಪ್ತವ್ಯಂ ಇತಿ ಕಶ್ಚನ ವಿದ್ವಾನ್ ನ ಬ್ರೂತೆ. ತಸ್ಮಾತ್ ಯಹ ಕೇವಲಂ ಸಮಾಧಿಂ ಅನುತಿಷ್ಠತಿ ತತ್ರ ತಸ್ಯ ಜ್ಞಾನಂ ನೋದೇತಿ ಬ್ರಹ್ಮಜ್ಞಾನಂ ನ ಭವತಿ ತಸ್ಯ. ತಸ್ಮಾತ್ ಪ್ರಪಂಚಾಭಾವ ವ್ಯತಿರಿಕ್ತ ನಿರತಿಶಯಾನಂದರೂಪ ಬ್ರಹ್ಮಾಧಿಗತಿ. ತತ್ರ ಸಮಾಧೌ ತು ಪ್ರಪಂಚಾಭಾವಃ ಅನುಭೂಯತೆ ಕಿಂತು ಪ್ರಪಂಚಾಭಾವ ವ್ಯತಿರಿಕ್ತಂ ಯದ್ ಬ್ರಹ್ಮ ವರ್ತತೆ. ಬ್ರಹ್ಮ ಇತ್ಯುಕ್ತೆ ಪ್ರಪಂಚಾಭಾವಃ ನ. ಬ್ರಹ್ಮ ತು ಸಚ್ಚಿದಾನಂದರೂಪಂ ಭವತಿ. ತಾದೃಶಸ್ಯ ಬ್ರಹ್ಮಣಃ ಅಧಿಗತಿಃ ವಾಕ್ಯಂ ವಿನಾ ನ ಸಂಭವತಿ. ತಸ್ಯ ವೇದಾಂತವಾಕ್ಯವ್ಯತಿರಿಕ್ತ ಪ್ರಮಾಣಗೋಚರತ್ವಾತ್. ಕುತಃ ವಾಕ್ಯಂ ವಿನಾ ನ ಭವತಿ ಇತಿ ಚೇತ್ ಬ್ರಹ್ಮ ವೇದಾಂತವ್ಯತಿರಿಕ್ತ ಪ್ರಮಾಣಗೋಚರಂ ನ ಭವತಿ. ವೇದಾಂತೈಕವೇದ್ಯಂ ಭವತಿ ತದ್ಬ್ರಹ್ಮ ಇತ್ಯೇತತ್ ಶಾಸ್ತ್ರೇಷು ಸಿದ್ಧಂ ವರ್ತತೆ. ನಾವೇದವಿನ್ಮನುತೆ ತಂ ಬೃಹಂತಂ ನಾವೇದವಿನ್ಮನುತೆ ತಂ ಬೃಹಂತಂ ಇತಿ ವಾಕ್ಯಮೇವ ತತ್ರ ಪ್ರಮಾಣಂ. ವೇದವಾಕ್ಯಮೇವ ಇತ್ಯುಕ್ತೆ ವೇದಾಂತವಾಕ್ಯಮೇವ ತತ್ರ ಪ್ರಮಾಣಂ ಭವತೀತಿ. ಅಪಿ ಚ ಔಪನಿಷದಂ ಪುರುಷಂ ಪೃಚ್ಛಾಮಿ. ಪುರುಷಃ ಬ್ರಹ್ಮ ಔಪನಿಷದಃ ಔಪನಿಷದೋ ಭವತಿ ಬ್ರಹ್ಮ ಇತ್ಯುಕ್ತೆ ಉಪನಿಷತ್ ಪ್ರಮಾಣವೇದ್ಯಂ ಭವತಿ. ತಸ್ಮಾತ್ ತತ್ರ ಸಾಧನಾಂತರಂ ನಾಸ್ತಿ ಇತ್ಯಭಿಪ್ರಾಯಃ. ಅಗ್ರಿಮಸ್ಯ ಶ್ಲೋಕಸ್ಯ ಸಂಬಂಧಃ ವಾಕ್ಯಂಚ ಪ್ರತಿಪಾದನಾಯ ಪ್ರವೃತ್ತಂ ಸತ್ ಪ್ರತಿಪಾದಯತ್ಯೇವ ಸರ್ವಪ್ರಮಾಣಾನಾಮಪಿ ಏವಂ ವೃತ್ತತ್ವಾತ್. ನಾಹಂಗ್ರಾಹ್ಯೇನ ತದ್ಧೀನೇ ನ ಪಠ್ಯತಾಂ. ನಾಹಂಗ್ರಾಹ್ಯೇನ ತದ್ಧೀನೇ ನ ಪ್ರತ್ಯಂಗ್ನಾಪಿ ದುಃಖಿನೀ. ವಿರೋಧಃ ಸದಸೀತ್ಯಸ್ಮಾತ್ ವಾಕ್ಯಾಭಿಜ್ಞಸ್ಯ ಜಾಯತೆ. ಅತ್ರ ಕಸ್ಯಾಶ್ಚಿತ್ ಅನ್ಯಸ್ಯಾಹ ಶಂಕಾಯಾಹ ಸಮಾಧಾನಮುಚ್ಯತೆ. ತತ್ರ ಶಂಕಾ ವ್ಯಾಖ್ಯಾನೆ ದ್ರಷ್ಟವ್ಯಾ ಭವತಿ. ವ್ಯಾಖ್ಯಾನಂ ನನು ವಾಕ್ಯಮಪಿ ಪ್ರಮಾಣಾಂತರ ಸಂವಾದಾಭಾವಾತ್ ಸ್ವಾರ್ಥಂ ನಿಶ್ಚಾಯಯಿತುಂ ನ ಶಕ್ನೋತಿ ಇತ್ಯತ ಆಹ. ವಾಕ್ಯಂಚೇತಿ ಪೂರ್ವಪಕ್ಷಿ ಪೃಚ್ಛತಿ ನನು ವಾಕ್ಯಮಪಿ ಪ್ರಮಾಣಾಂತರ ಸಂವಾದಾಭಾವಾತ್ ಯದ್ವೇದಾಂತವಾಕ್ಯಂ ವರ್ತತೆ
तत्र प्रमाणान्तर संवादः नास्ति इति पूर्वपक्षी ब्रूते। वेदान्तवाक्यं जीवब्रह्मणोः ऐक्यं प्रतिपादयति, किन्तु अन्यानि प्रमाणानि तन्न प्रतिपादयन्ति, किन्तु तद्विरुद्धम् एव किञ्चित् प्रतिपादयन्ति दृश्यन्ते। तस्मात् तत्र प्रमाणान्तरसंवादः नास्ति, किन्तु प्रमाणान्तरविसंवादः एव दृश्यते। यद्वेदान्तवाक्येन प्रतिपाद्यते तत्र प्रमाणान्तराणां विरोध एव दृश्यते, संवादो न दृश्यते। तस्मात् स्वार्थं निश्चाययितुं वाक्यं न शक्नोति। वाक्यम् अपि स्वार्थं निश्चाययितुं न शक्नोति। वाक्यं निश्चितं ज्ञानम् उत्पादयितुं न शक्नोति इति प्रश्नः। अत आह तस्य उत्तरं वाक्यञ्चेति। मूले वाक्यञ्च प्रतिपादनाय प्रवृत्तं सत् प्रतिपादयत्येव। किञ्चिद्वाक्यं स्वस्य तात्पर्यविषयस्य प्रतिपादनाय प्रवृत्तं सत् तं विषयं प्रतिपादयत्येव। इत्युक्ते तत्र प्रमाणान्तरसंवादो नापेक्षितः। प्रमाणान्तरसंवादम् अपेक्ष्य किञ्चित् प्रमाणं स्वविषयं न प्रतिपादयति। कुतः सर्वप्रमाणानामपि एवं वृत्तत्वात्। न केवलं वाक्यरूपं प्रमाणं, किन्तु सर्वाण्यपि प्रमाणानि एवमेव प्रवर्तन्ते। कथं? स्वविषयप्रतिपादने, स्वविषयज्ञापने तेषां प्रमाणानां प्रमाणान्तरसंवादो नापेक्षितो भवति। वस्तुतः प्रमाणान्तरविरोधाभाव एव पर्याप्तो भवति। प्रमाणान्तरैः न विरुध्यते चेत् किञ्चित् प्रमाणं स्वविषयं प्रतिपादयितुं समर्थं भवति। अत्रापि वेदान्तवाक्यम् अपि प्रमाणान्तरसंवादं नापेक्षते। इत्युक्ते यद्वेदान्तेन प्रतिपाद्यते तत्र अन्यान्यपि प्रमाणानि तमेव विषयं विषयीकुर्युः इति कदाचिन्न भवति। न अपेक्षितमपि तत्। कुतः? यद्वेदान्तवेद्यं ब्रह्म तत्र अन्येषां प्रमाणानां प्रवृत्तिर्न भवत्येव, प्रमाणान्तर अवेद्यत्वात्। तस्मात् प्रमाणान्तरसंवादः तत्र न भवत्येव। प्रमाणान्तरविसंवादो भवति वा इति चेत् अविचारदशायां प्रमाणान्तरविरोधः वर्तमान इव भाति। वेदान्तेन तु अद्वैतं प्रतिपाद्यते, किन्तु अस्माभिस्तु द्वैतमेव दृश्यते। प्रत्यक्षादिभिः प्रमाणैः द्वैतमेव दृश्यते इति प्रमाणान्तरविरोधशङ्का
अविचारदशायां तिष्ठति। किन्तु विचार्यमाणे सति अस्माभिरवगम्यते वस्तुतः प्रमाणान्तरविरोधोऽपि नास्ति इति। कुतः? यत् अन्यैः प्रमाणैः यज्ञाप्यते तत्सर्वं तु व्यावहारिकमेव, न पारमार्थिकम्। अस्माभिः द्वैतं तु दृश्यते प्रत्यक्षादिभिः प्रमाणैः, द्वैतं तु ज्ञायते, किन्तु तस्य द्वैतस्य पारमार्थिकत्वं प्रत्यक्षादिभिः प्रमाणैः ज्ञायते वा इति चेत् न ज्ञायते। द्वैतस्य वास्तवत्वं प्रत्यक्षादिभिः प्रमाणैर्न ज्ञायते। एवं सति पारमार्थिकम् अद्वैतं प्रतिपादयतः वेदान्तस्य प्रमाणान्तरैः विरोधो नास्ति। तस्मात् तत्र प्रमाणान्तरविरोधाभावात् प्रमाणान्तरविसंवादाभावात् वाक्येन यत् प्रतिपादितं तत् अबाधितमेव तिष्ठति। व्याख्यानं ननु न स्वविषयावबोधनाय प्रवृत्तानां प्रमाणानां प्रमाणान्तरसंवादाभावात् अप्रतिपादकत्वं ब्रूमः। किन्तु तद्विरुद्धार्थत्वादिति। अत्र पूर्वपक्षी भूयोपि पृच्छति। पूर्वपक्षी ब्रूते ननु स्वविषयावबोधनाय प्रवृत्तानां प्रमाणानां यानि प्रमाणानि स्वविषयावबोधनाय प्रवृत्तानि तेषां प्रमाणान्तरसंवाद अभावात् अप्रतिपादकत्वं वयं न ब्रूमः। प्रमाणान्तरसंवादो नास्तीति अस्य प्रमाणस्य अप्रतिपादकत्वं वयं न ब्रूमः। किं तर्हि तद्विरुद्धार्थत्वादिति। अन्यानि प्रमाणानि तद्विरुद्धमेव प्रतिपादयन्ति। अथवा अत्र तद्विरुद्धार्थत्वादित्युक्ते अस्य प्रमाणस्य प्रमाणान्तरविरुद्धार्थत्वादिति। तद् इत्यत्र तच्छब्दः प्रमाणान्तरविषयः। प्रमाणान्तरविरुद्धत्वात् प्रमाणान्तरविरुद्धार्थत्वात् अस्य प्रमाणस्य इत्युक्ते वेदान्तवाक्यरूपस्य प्रमाणस्य अप्रतिपादकत्वं ब्रूते। अप्रतिपादकत्वं वयं ब्रूमः इति पूर्वपक्षी ब्रूते। तत्राह तत्र सिद्धान्ती ब्रूते नाहम् इति। अत्र पूर्वपक्षिणः अभिप्रायः एवं वर्तते। वेदान्तेन जीवब्रह्मणोः ऐक्यं प्रतिपाद्यते, किन्तु अस्माकं तु जीवब्रह्मणोः भेदः प्रमाणान्तरैः अस्माभिर्ज्ञायते। प्रमाणान्तरैः प्रमुखतः प्रत्यक्षप्रमाणेनैव
जीवब्रह्मणोः भेदः प्रदर्श्यते। कुतः? अस्माकं सर्वेषां प्रत्यक्षतः अयमनुभवो वर्तते, अहं जीवः इति। अहं मनुष्यः, अहं पुमान्, अहं इंद्रियवान्, अहं काणः, अहं कुब्जः, अहं बधिरः, अहं बुद्धिमान्, अहम् अल्पबुद्धिमान्, एवं अस्माकं प्रत्यक्षो वर्तते। किन्तु तत्त्वमसीति ब्रुवद्वेदान्तवाक्यम् एतद्विरुद्धमेव किञ्चित् प्रतिपादयति इति वेदान्तवाक्यार्थः प्रमाणान्तरार्थविरुद्धो भवति। तस्मात् वेदान्तवाक्यस्य अप्रतिपादकत्वम् आशंकितं पूर्वपक्षिणा। तत्र सिद्धान्ती ब्रूते मूले नाहङ्ग्राह्येन तद्धीने न प्रत्यङ्नापि दुःखिनी विरोधः सदसीत्यस्मात् वाक्याभिज्ञस्य जायते। सिद्धान्ती ब्रूते अयं प्रमाणान्तरविरोधः केन अवगम्यते, केन मन्यते इति चेत् प्रमाणान्तरविरोधं कः मन्यते इति चेत् यस्य सम्यक् वाक्यार्थबोधः नास्ति, यः वाक्यार्थं सम्यक् नावगतवान्, तेन प्रमाणान्तरविरोधः आशंक्यते। किन्तु यः वाक्यार्थं सम्यक् ज्ञातवान्, वाक्यार्थं सम्यक् ज्ञातवान् इत्युक्ते वाक्ये यानि पदानि सन्ति तेषां पदानाम् अर्थमपि सम्यक् ज्ञातवान्, तत्र पदार्थः कः इत्येतदपि अयं सम्यक् ज्ञातवान्, तत्पूर्वकं वाक्यार्थमपि सम्यगेव अवगतवान्। तस्य पुरुषस्य, तादृशस्य पुरुषस्य प्रमाणान्तरविसंवादो नास्ति। तादृशः पुरुषः वेदान्तवाक्यं प्रमाणान्तरविरुद्धमिति न मन्यते। सः सम्यगवगच्छति तत्त्वमसीति वाक्यं केनापि प्रमाणेन न विरुद्धम् इति। तत्कथमित्युक्ते तस्य देहे वा इन्द्रिये वा बुद्धौ वा आत्मबुद्धिर्नास्ति। तत्र तत्त्वमसीत्यत्र यत्त्वं पदं वर्तते तस्य अर्थं सः सम्यक् जानाति। त्वं पदस्य अर्थः शरीरं वा बुद्धिर्वा इन्द्रियाणि वा न भवन्ति इत्येतत् सः सम्यक् अवगच्छति। तस्मात् तस्य विरोधो न भासते। किन्तु त्वं पदेन किं लक्षितम् इति चेत्, किं विवक्षितम् इति चेत्, त्वं पदेन देहेन्द्रियादिभ्यः देहेन्द्रियसङ्घातात् विलक्षणं यत् विलक्षणं यत् चैतन्यं वर्तते, विलक्षणः यः प्रत्यगात्मा वर्तते, सः प्रत्यगात्मैव त्वं पदलक्ष्यः इत्येतत् सः सम्यगवगच्छति। तस्मात् तस्य विरोधो न दृश्यते।
श्लोकं दृश्यताम्। सदसि इत्यस्मात् वाक्यात् सत् असि इत्युक्ते तत्त्वमसि, तत्र तत् इत्यस्य सत् इत्येवार्थः। छान्दोग्योपनिषदि षष्ठः अध्यायः, तत्र प्रकरणं दृश्यते चेद् वस्तुतः सदेव सौम्येदमग्र आसीदित्यस्ति। तदेव सत् तत्त्वमसीत्यत्र तच्छब्देन परामृश्यते। तस्मात् तत् इत्युक्ते सदेव। तत्र कस्यचित् शङ्का नास्ति। सत् असि, असि इत्युक्ते त्वम् असि, सत् त्वम् असि इत्यस्माद् वाक्यात् इति वाक्यं श्रुत्वा कश्चन वाक्यार्थं प्रतिपद्यते। यः वाक्यार्थं सम्यक् प्रतिपद्यते सः वाक्याभिज्ञः इत्युच्यते। वाक्याभिज्ञस्य यः वाक्याभिज्ञो भवति तस्य अहङ्ग्राह्ये, अत्र अहङ्ग्राह्ये इत्युक्ते शरीरे इत्यर्थः। स्थूलशरीरे विरोधः न जायते इत्युक्ते शरीरम् अधिकृत्य इदं वाक्यं विरुद्धम् इति तस्य बुद्धिर्न भवति। कुतः? सः जानाति त्वं पदस्य इदं शरीरं नार्थः, किन्तु शरीरभिन्नः आत्मा इति सः जानाति। यः त्वं पदार्थं नावगच्छति, अहं शरीरः इत्येव मन्यते, अहं शरीरमित्येव मन्यते, तस्य विरोधो जायते। शरीरः कथं ब्रह्म भवितुमर्हति इति तस्य बुद्धौ विरोधाभासो जायते, विरोधबुद्धिर्जायते, इदं विरुद्धम् इति बुद्धिर्जायते। किन्तु वाक्याभिज्ञस्य अहङ्ग्राह्ये शरीरे विरोधो न जायते, विरोधो न जायते। तद्धीने, तद्धीने इत्युक्ते अत्र अहङ्ग्राह्यः, अहङ्ग्राह्यम् इत्यनेन शरीरं विवक्षितम्। शरीरम् अहङ्ग्राह्यम् इति किमर्थमुच्यते इति चेत्, शरीरं प्रायः बहुभिः जनैः शरीरे एव अहम् इति अभिमानो वर्तते। प्रायः सर्वेषाम् अज्ञानिनां शरीरे एव अहमित्यभिमानो दृश्यते। लोके यत् अहम् इति प्रायः अभिमन्यते तत् अहङ्ग्राह्यम् इत्युक्तम्। अहम् इति ग्राह्यम् इत्युक्ते अहम् इति वेद्यं, यत् जनैः अहम् इति वेद्यते, जनैः अहम् इति विद्यते, तत् शरीरम् इति कृत्वा अहङ्ग्राह्ये इत्युक्ते शरीरे इत्यर्थः। तद्धीने इत्युक्ते अहं प्रत्ययहीने इत्यर्थः। तत् किमिति चेत् इन्द्रियम्। इन्द्रिये अस्माकम् अहम् इति बुद्धिर्न भवति, शरीरे भवति। शरीरे प्रायः अहं शरीरम् इति केनचित् नोच्यते, किन्तु अहं मनुष्यः, अहं कृशः, अहं स्थूलः
एते अभिमानाः शरीरे एव भवन्ति खलु। शरीरमेव मनुष्यो वा कृशो वा स्थूलो वा भवति। तस्मात् अहं मनुष्यः, अहं कृशः, अहं स्थूलः इत्येते अभिमानाः शरीरे अहम् इति अभिमानं प्रदर्शयन्ति। अपि च तद्धीने, तद्धीने यत् इत्युक्ते अहं प्रत्ययहीने इत्युक्ते इन्द्रिये इत्यर्थः। इन्द्रियेषु प्रायः अस्माभिः अहम् इति नाभिमन्यते। कश्चित् एवं न ब्रूते, अहं चक्षुः इति कश्चन न ब्रूते। अहं चक्षुः, अहं श्रोत्रम् इति कश्चिन्न ब्रूते। मम चक्षुः मम श्रोत्रम् इत्येव ब्रूते खलु। तस्मात् इन्द्रियं तद्धीनं भवति इत्युक्ते अहं प्रत्ययहीनं भवति, अहमित्यभिमानवर्जितं भवति। अज्ञानिनोऽपि, अज्ञानी अपि न ब्रूते अहं चक्षुः इति। तस्माद् इन्द्रियं तद्धीनम् इत्युक्तम्। तद्धीने इत्युक्ते इन्द्रिये अपि तस्य विरोधो न भवति, वाक्याभिज्ञस्य विरोधो न भवति। वाक्य अनभिज्ञस्य कदाचित् विरोधः स्यात्। यः आत्मानम् इन्द्रियसङ्घातरूपं मन्यते, कश्चन इन्द्रियात्मवादी वर्तते, तस्य युक्तिः का इति चेत् अहङ्काणः, अहं बधिरः, अहं पश्यामि इति इन्द्रियधर्मेषु इन्द्रियक्रियासु च अस्माकम् अभिमानो भवति। इन्द्रिये एव अभिमानः भवन्न दृश्यते, किन्तु इन्द्रियधर्मेषु अस्माकम् अभिमानो भवति। इन्द्रियधर्माः अस्माकं धर्माः इत्येव अस्माभिश्चिन्त्यते। अहं काणः, अहं बधिरः। वस्तुतः इन्द्रियधर्मेपि अहमिति बुद्धिर्न भवति, मम इति बुद्धिर्भवति। यद् इन्द्रियस्य धर्म तद् मम धर्म इति बुद्धिर्भवति। यथा चक्षुषः अन्धत्वं मम अन्धत्वम् इति बुद्धिर्भवति। तस्मात् इन्द्रियाण्येव आत्मा इति तस्य मतं भवति। तस्य इन्द्रियाणि आदाय तत्त्वमसीति वाक्यस्य विरोधो दृश्यते। किन्तु यः वाक्यार्थं जानाति सम्यक्, तस्य तद्धीने इत्युक्ते इन्द्रियेष्वपि विरोधो नास्ति। प्रत्यङ् इत्युक्ते प्रत्यगात्मनि विरोधो नास्ति। कुतः? प्रत्यगात्मा तु सच्चिदानन्दलक्षणः एव वर्तते। सच्चिदानन्दरूपो वर्तते, चैतन्यस्वरूपो वर्तते। तस्मात् तत्र सता एकत्वं वर्तते एव, ब्रह्माभिन्नत्वं वर्तते एव, सिद्ध्यत्येव इति कृत्वा तत्रापि विरोधो नास्ति। शरीरे इन्द्रिये च अनात्मत्वात् विरोधो नास्ति। प्रत्यगात्मनः आत्मत्वं वर्तते, तस्य शुद्धचिद्रूपत्वात्, तस्य सत्वं सच्चिदानन्दरूपत्वात् तत्सदेव इति तत्रापि विरोधो नास्ति। अपि च दुःखिनि अपि
दुःखिनी इत्युक्ते यः अन्तःकरणविशिष्टः आत्मा, अन्तःकरणविशिष्टः आत्मा दुःखी इत्युच्यते। अहं सुखी अहं दुःखी इति यदि कश्चित् ब्रूते तर्हि सः अन्तःकरणेन, तस्य अन्तःकरणेन सह अभिमानो वर्तते। तस्मात् सः अन्तःकरणविशिष्टो भवति। अन्तःकरणविशिष्टेपि अस्य विरोधो नास्ति। कुतः? अयं वाक्याभिज्ञो जानाति अहम् अन्तःकरणविशिष्टो नास्मि, अहं शुद्धचैतन्योऽस्मि इति सः जानाति। शुद्धचैतन्यमेव अहमस्मि, शुद्धचिदेवाहमस्मि इति सः जानाति। तस्मात् तत्रापि विरोधो नास्ति। दुःखिनि अपि विरोधः न जायते। तस्मात् अस्मात् तत्त्वमसीति वाक्याद् यज्ञानमुत्पद्यते तत् प्रमाणान्तरविरोधि न भवति। प्रत्यक्षादिप्रमाणविरोधि वस्तुतः न भवति। तस्मात् प्रमाणान्तरविरोधाभावात् तत्त्वमस्यादिवाक्यं स्वार्थं प्रतिपादयितुं समर्थं भवति। इदानीं विरम्यते। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शान्तिः शान्तिः शान्तिः।